श्रीकृष्णावतारः आनन्दरूप भगवन्नयितेऽवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीयमाणैः कान्तिव्रजैरिव घनाघनमण्डलैर्द्यामावृण्वती विरुरुचे किल वर्षवेला आशासु शीतलतरासु पयोदतोयैः आशासिताप्तिविवशेषु च सज्जनेषु नैषा करोदयविधौ निशिमध्यमायां क्लेशापहस्त्रिजगतां त्वमिहाविरासीः बाल्यस्पृशापि वपुषा ददुषा विभूतिः उद्यत्किरीटकटकाङ्गदहारभासा शङ्कारिवारि जगदा परिभासितेन मेघासितेन परिलेसितसूतिगेः वक्षस्थले सुखनिलीन विलासि लक्ष्मी मन्दाक्षलक्षित कटाक्ष विमोक्ष भेदैः तन्मन्दिरस्य खलकं सकृतामलक्ष्मीम् उन्मार्जयन्निव विरेजित वासुदेव शौरिस्तु धीर मुनिमण्डलचेतसोऽपि दूरस्थितं वपुरुदीक्ष्य निजेक्षणाभ्याम् आनन्दबाष्पपुलकोद्गमगद्गदार्द्रः तुष्टावदृष्टिमकरन्दरसं भवन्तम् देवप्रसीद परपूरुषतापवल्ली निर्लूणदात्र समनेत्रकलाविलासिन् खेदानपाकुरु कृपा गुरुभिः कटाक्षैः इत्यादितेन मुदितेन चिरं नुतो भूः मात्रा च नेत्रसलिलास्त्रितगात्रवल्या स्तोत्रैरभिष्टुतगुणः करुणालयस्त्वं प्राचीनजन्मयुगलं प्रतिबोध्यताभ्यां मातुर्गिरादधित मानुषबालवेषम् त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यत्यासमारचयितुं सहि शूरसूनुः त्वां हस्तयोरधितचित्तविधार्यमार्यैः अम्बोरुहस्तकलहं सकिशोररम्यं जाता तदा पशुपसद्मनियोगनिद्रा निद्राविमुद्रितमथाकृतपौरलोकम् त्वत्प्रेरणात् किमिव चित्रमचेतनैर्यद्वारैः स्वयं व्यघटि सङ्घटितैः सुगाढम् शेषेण भूरि फणवारितवारिणाथ स्वैरं प्रदर्शितपतो मणिदीपितेन त्वां धारयन् स खलु धन्यतमः प्रतस्ते सोऽयं त्वमीश मम नाशय रोगवेगान्।